ओम नमो भगवते वासुदेवाय। अथ त्रयोदशोऽध्यायः। सूत उवाच, निशम्य कौशारविणोपवर्णितं ध्रुवस्य वैकुण्ठपदाधिरोहणं प्ररूढभावो भगवत्यधोक्षजे प्रष्टुं पुनस्तं विदुरः प्रचक्रमे। विदुर उवाच, केते प्रचेतसो नाम कस्यापत्यानि सुव्रत कस्यान्ववाये प्रख्याताः कुत्र वा सत्रमासत। मन्ये महाभागवतं नारदं देवदर्शनं येन प्रोक्तः क्रियायोगः परिचर्या विधिर्हरेः स्वधर्मशीलैः पुरुषैः भगवान् यज्ञपुरुषः युज्यमानो भक्तिमता नारदेनेरितः किल। यास्तादेवर्षिणा तत्र वर्णिता भगवत्कथाः मह्यं शुश्रूषवे ब्रह्मन् कार्ष्णीयनाचष्टुमर्हसि। मैत्रेय उवाच, ध्रुवस्य चोल्कलः पुत्रः पितरि प्रस्थिते वनं सार्वभौमश्रियं न इच्छद् अधिराजासनं पितुः। स जन्मनोपशान्तात्मा निस्सङ्गः समदर्शनः ददर्श लोके विततम् आत्मानं लोकमात्मनि। आत्मानं ब्रह्मनिर्वाणं प्रत्यस्तमित विग्रहम् अवबोधरसैकात्म्यमानन्दमनुसन्ततम् अव्यवच्छिन्नयोगाग्निदग्धकर्ममलाशयः स्वरूपमवरुन्धानो नात्मनोऽन्यं तदैक्षत। जडान्धबधिरोन्मत्तमूकाकृतिः अतन्मतिः लक्षितः पथि बालानां प्रशान्तार्चिरिवानलः मत्वा तं जडमुन्मत्तं कुलवृद्धाः समन्त्रिणः वत्सरं भूपतिं चक्रुः यवीयां सम्भ्रमेः सुतं। सुर्वीधिर्वत्सरस्येष्टा भार्या सूत षडात्मजान् पुष्पार्णं तिग्मकेतुं च इषमूर्जं वसुं जयं पुष्पार्णस्य प्रभाभाज्या दोषा च द्वे बभूवतुः। प्रातर्मध्यन्दिनं सायम् इति ह्यासन् प्रभासुताः प्रदोषो निशितो व्युष्ट इति दोषासुतास्त्रयः। व्युष्टः सुतं पुष्करिण्यां सर्वतेजसमादधे सचक्षुः सुतमाकूत्यां पत्न्यां मनुमवापः। मनोरसूतमहिषी विरजानड्वला सुतान् पुरुंकुत्सं त्रितं द्युम्नं सत्यवन्दमृतं व्रतम् अग्निष्टोममतीरात्रं प्रद्युम्नं शिबिमुल्मुकम्। उल्मुको जनयत पुत्रान् पुष्करिण्यां षडुत्तमान् अङ्गं सुमनसंख्यादिं क्रतुमङ्गिरसं गयम्। सुनीथाङ्गस्य या पत्नी सुषुवेवेनमुल्बणम् यद्दौशील्यात् सराजर्षिः निर्विण्णो निरगात् पुरात्। यमङ्गः शेपुः कुपिता वाग्वज्रा मुनयः किल गदासोऽस्तस्य भूयस्ते ममन्धुर्दक्षिणं करम्। अराजके तदा लोके दस्युभिः पीडिताः प्रजाः जातो नारायणांशेन प्रथुराद्यः क्षिदीश्वरः। विदुर उवाच, तस्य शीलनिधेः साधोः ब्रह्मण्यस्य महात्मनः राज्ञः कथमभूद्दुष्टा प्रजा यद्विमनाययौ किं वा मुहोवेन उद्दिश्य ब्रह्मदण्डमयूयुजन् दण्डव्रतधरे राज्ञि मुनयो धर्मकोविदाः। नावध्येयः प्रजापालः प्रजाभिरघवानपि यदसौ लोकपालानां बिभर्त्योजः स्वतेजसा। एतदाख्या हि मे ब्रह्मन् सुनीथात्मजचेष्टितं श्रद्धधानाय भक्ताय त्वं परावरवित्तमः। मैत्रेय उवाच, अङ्गोऽश्वमेधं राजर्षिः आजहारमहाक्रतुं नाजग्मुर्देवतास्तस्मिन्नाहूता ब्रह्मवादिभिः। तमूचुर्विस्मितास्तत्र यजमानमथर्त्विजः हवींषि हूयमानानि न ते गृह्णन्ति देवताः। राजन् हवींष्यदुष्टानि श्रद्धया साधितानि ते छन्दांसयातयामानि योजितानि धृतव्रतैः। न विदामेह देवानां हेळनं वयमण्वपि यन्न गृह्णन्ति भागान् स्वान्
ये देवाः कर्मसाक्षिणः। मैत्रेय उवाच अंगो द्विजवचः श्रुत्वा यजमानः सुदुर्मनाः तत्प्रष्टुं व्यसृजद्वाचं सदस्यांस्तदनुज्ञया नागच्छन्त्याहुता देवा न गृह्णन्ति गृहाणिह सदसस्पतयो ब्रूत किमवद्यं मया कृतम्। सदसस्पतय ऊचुः नरदेवेह भवतो नाघं तावन्मनाक्स्थितम् अस्त्येकं प्राक्तनमघं यदि हेदृक् त्वमप्रजः तथा साधय भद्रं ते आत्मानं सुप्रजं नृप इष्टस्ते पुत्रकामस्य पुत्रं दास्यति यज्ञभुग् तथा स्वभागधेयानि ग्रहीष्यन्ति दिवौकसः यद्यज्ञपुरुषः साक्षात् अपत्याय हरिर्वृतः तांस्तान् कामान् हरिर्दद्यात् यान् यान् कामयते जनः आराधितो यथैवैष तथा पुंसां फलोदयः इति व्यवसिता विप्राः तस्य राज्ञः प्रजातये पुरोडाशं निरवपन् शिपिविष्टाय विष्णवे तस्मात् पुरुष उत्तस्थौ हेममाल्यमलाम्बरः हिरण्मयेन पात्रेण सिद्धमादाय पायसं सविप्रानुमतो राजा गृहीत्वाञ्जलिनौदनम् अवघ्राय मुदायुक्तः प्रादात् पत्न्या उदारधीः सा तत्पुंसवनं राज्ञी प्राश्य वै पत्युरादधे गर्भं काल उपावृत्ते कुमारं सुषुवे प्रजा स बाल एव पुरुषो मातामहमनुव्रतः अधर्मांशोद्भवं मृत्युं तेनाभवदधार्मिकः स शरासनमुद्यम्य मृगयुर्वनगोचरः हन्त्यसाधुर्मृगान् दीनान् वेणोऽसावित्यरौज्जनः आक्रीडे क्रीडतो बालान् वयस्यानतिदारुणः प्रसह्य निरनुक्रोशः पशुमारममारयत् तं विचक्ष्य खलं पुत्रं शासनैर्विविधैर्नृप यद् आनशासितुं कल्पो भृशमासीत् सुदुर्मनाः प्रायेणाभ्यर्चितो देवो ये प्रजा गृहमेधिनः कदपत्यभृतं दुःखं येन विन्दन्ति दुर्भरं यतः पापीयसी कीर्तिः अधर्मश्च महानृणां यतो विरोधः सर्वेषां यत आधिरनन्तकः कस्तं प्रजापदेशं वै मोहबन्धनमात्मनः पण्डितो बहुमन्येत यदर्थाः क्लेशदा गृहाः कदपत्यं वरं मन्ये सदपत्याच्छुजां पदात् निर्विद्येत गृहान्मर्त्यो यत्क्लेशनिवहा गृहाः एवं स निर्विण्णमना नृपो गृहात् निशीथ उत्थाय महोदयोदयात् अलब्धनिद्रोऽनुपलक्षितो नृभिः हित्वा गतो वेन सुवं प्रसुप्तां विज्ञाय निर्विद्यगतं पतिं प्रजाः पुरोहितामात्यसुहृद्गणादयः विजिक्युरुर्व्यामतिशोककादरा यथा निगूढं पुरुषं कुयोगिनः अलक्षयन्तः पदवीं प्रजापतेः हतोद्यमाः प्रत्युपसृत्यते पुरीं ऋषीन् समेतानभिवन्द्य साश्रवो न्यवेदयन् पौरवभर्तृविप्लवं श्रीहरये नमः। इति श्रीमद्भागवते महापुराणे चतुर्थस्कन्धे त्रयोदशोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।